अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुऋषिः, अनुष्टुप् छन्दः, श्री महालक्ष्मी देवता, मन्त्रोदिता देव्यबीजं, नवावर्णमन्त्रशक्तिः, श्री सप्तशति मन्त्रसत्त्वं, श्री जगदाम्बा प्रीत्यर्थे स्तोत्रपारायणे जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोऽस्तु ते। मधुकैटभवरावि विद्यातृ वरदे नमः। रूपं देहि जयं देहि यशो देहि विशो जहि। महिषासुरनिर्नाशिनी विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि विशो जहि। वदिताङ् वन्दिताङ्घ्रियुगदे युगे देवी देवी सौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि। रक्तं बीजवदो देवी चण्डमुण्ड विनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि। नतेभ्यव सर्वदा भक्त्या चण्डिका प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि। स्तुवज्जो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि। चण्डिके सततं मे त्वामर्चयन्ति भक्तितः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। देवी सौभाग्यमारोग्यं देहि देवि परं सुखं। रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि द्विषतां दासं विदेहि मुच्चकैः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। विदेहि देवी कल्याणं विदेहि द्विपुतां श्रियं। रूपं देहि जयं देहि यशो देहि द्विषो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि द्विषो जहि। प्रचण्डदैत्यदर्पघ्नीं चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्ता संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि। कृष्णेन संस्तुते देवी सर्वद्रक्ष्मा तदाम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि। हिमाचलनुता नाथा पूजिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि। सुरासुरशिरो रत्न निष्णुष्ट चरणाम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि। इन्द्राणीपति सद्भावा पूजिते परमेश्वरि। रूपं देहि जयं देहि।